हिमालयकृतं शिवस्तोत्रम् हिमालय उवाच त्वं ब्रह्मा सृष्टिकर्ता च त्वं विष्णुः परिपालकः त्वं शिवदोऽनन्ता सर्वसंहारकारकः त्वमीश्वरो गुणातीतो ज्योतिरूपः सनातना प्रकृतिश्च प्राकृताः प्रकृतेः परा नानारूप विधाता त्वं भक्तानां ध्यानहेतवे येषु रूपेषु यत् प्रीतिश तद्रूपं बिभर्षि च सूर्यस्तं सृष्टिजनक आधारा सर्व तेजसां सोमस्तं शपाता च सततं शीत रश्मिना वायुस्तं वरुणसतं च त्वमग्निः सर्वदाता इन्द्रस्तं देवराजश्च कालो मृत्युर्मसतथा मृत्युञ्जयो मृत्यु काले कालो यमन्तकः वेदस्त्वं वेदकर्ता च वेदवेदं पारगः विदुषां जनकसतुं च विद्वांसश्च विदुषां गुरु मन्त्रस्तं हि जपस्तं हि तपस्तं तत् फलप्रदा वाक्तं वाग्देवी त्वं तत्कर्ता तत् गुरु स्वयं सरस्वती बीजं कस्य त्वां स्तुतिमीहेश्वरा इत्युक्त्वा शैलेन्द्रतस्थौ धृत्वा पदम् अम्बुजम् तत्रोवास तमाबोध्य चावरुणा वृक्षसचिवा स्तोत्रमेतन् महापुण्यं त्रिसन्ध्यं या पाठे नरा मोचयते सर्व पापे भयो भयश्च वारणवे अपुत्रो लभते पुत्रं मासमेकं पठेत यदि भार्या
वेदराज्यम् शङ्करस्य प्रसादता कारागारे शंसाने च शत्रुग्रस्ते अतिसङ्कटे गभीरे अति जलातीर्णे भग्नपोते विषादने रणमध्ये महाभीते स्त्रजन्तो समनवीते सर्वतो मोचयते सतो त्वा शङ्करस्य प्रसादता सर्वतो मोचयते सतो त्वा शङ्करस्य प्रसादता सर्वतो मोचयते सतो त्वा शङ्करस्य प्रसादता शङ्करस्य प्रसादता